అందరికీ నమస్కారం. శ్రీమాత్రే నమః. ముందుగా వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. 108 దీపలక్ష్మి దేవతల స్తోత్రము, 70వ స్తోత్రము. ఓం హ్రీం శ్రీం హ్రీం ఐశ్వర్యలక్ష్మీ దేవ్యే నమః. ఐశ్వర్యలక్ష్మీ నమస్తుభ్యం सर्वमंगलकारिणी. रूपं देहि रसं देहि सौभाग्यारोग्य संपदः. ओम ह्रीं श्रीं ह्रीं ऐश्वर्यलक्ष्मी देव्ये नमः. ऐश्वर्यलक्ष्मी नमस्तुभ्यं सर्वमंगलकारिणी. रूपं देहि रसं देहि सौभाग्यारोग्य संपदः. ओम ह्रीं श्रीं ह्रीं ऐश्वर्यलक्ष्मी देव्ये नमः. ऐश्वर्यलक्ष्मी नमस्तुभ्यं सर्वमंगलकारिणी. रूपं देहि रसं देहि सौभाग्यारोग्य संपदः. ओम ह्रीं श्रीं ह्रीं ऐश्वर्यलक्ष्मी देव्ये नमः. ऐश्वर्यलक्ष्मी नमस्तुभ्यं सर्वमंगलकारिणी. रूपं देहि रसं देहि सौभाग्यारोग्य संपदः. ओम ह्रीं श्रीं ह्रीं ऐश्वर्यलक्ष्मी देव्ये नमः. ऐश्वर्यलक्ष्मी नमस्तुभ्यं सर्वमंगलकारिणी. रूपं देहि रसं देहि सौभाग्यारोग्य संपदः. ओम ह्रीं श्रीं ह्रीं ऐश्वर्यलक्ष्मी देव्ये नमः. ऐश्वर्यलक्ष्मी नमस्तुभ्यं सर्वमंगलकारिणी. रूपं देहि रसं देहि सौभाग्यारोग्य संपदः. ओम ह्रीं श्रीं ह्रीं ऐश्वर्यलक्ष्मी देव्ये नमः. ऐश्वर्यलक्ष्मी नमस्तुभ्यं सर्वमंगलकारिणी. रूपं देहि रसं देहि सौभाग्यारोग्य संपदः. ओम ह्रीं श्रीं ह्रीं ऐश्वर्यलक्ष्मी देव्ये नमः. ऐश्वर्यलक्ष्मी नमस्तुभ्यं सर्वमंगलकारिणी. रूपं देहि रसं देहि सौभाग्यारोग्य संपदः. ओम ह्रीं श्रीं ह्रीं ऐश्वर्यलक्ष्मी देव्ये नमः. ऐश्वर्यलक्ष्मी नमस्तुभ्यं सर्वमंगलकारिणी. रूपं देहि रसं देहि सौभाग्यारोग्य संपदः. ओम ह्रीं श्रीं ह्रीं ऐश्वर्यलक्ष्मी देव्ये नमः. ऐश्वर्यलक्ष्मी नमस्तुभ्यं सर्वमंगलकारिणी. रूपं देहि रसं देहि सौभाग्यारोग्य संपदः. ओम ह्रीं श्रीं ह्रीं
ऐश्वर्यलक्ष्मी देव्ये नमः। ऐश्वर्यलक्ष्मी नमस्तुभ्यं सर्वमङ्गलकारिणी। रूपं देहि रसं देहि सौभाग्यारोग्यसम्पदः। ॐ ह्रीं श्रीं ह्रीं ऐश्वर्यलक्ष्मी देव्ये नमः। ऐश्वर्यलक्ष्मी नमस्तुभ्यं सर्वमङ्गलकारिणी। रूपं देहि रसं देहि सौभाग्यारोग्यसम्पदः। ॐ ह्रीं श्रीं ह्रीं ऐश्वर्यलक्ष्मी देव्ये नमः। ऐश्वर्यलक्ष्मी नमस्तुभ्यं सर्वमङ्गलकारिणी। रूपं देहि रसं देहि सौभाग्यारोग्यसम्पदः। ॐ ह्रीं श्रीं ह्रीं ऐश्वर्यलक्ष्मी देव्ये नमः। ऐश्वर्यलक्ष्मी नमस्तुभ्यं सर्वमङ्गलकारिणी। रूपं देहि रसं देहि सौभाग्यारोग्यसम्पदः। ॐ ह्रीं श्रीं ह्रीं ऐश्वर्यलक्ष्मी देव्ये नमः। ऐश्वर्यलक्ष्मी नमस्तुभ्यं सर्वमङ्गलकारिणी। रूपं देहि रसं देहि सौभाग्यारोग्यसम्पदः। ॐ ह्रीं श्रीं ह्रीं ऐश्वर्यलक्ष्मी देव्ये नमः। ऐश्वर्यलक्ष्मी नमस्तुभ्यं सर्वमङ्गलकारिणी। रूपं देहि रसं देहि सौभाग्यारोग्यसम्पदः। ॐ ह्रीं श्रीं ह्रीं ऐश्वर्यलक्ष्मी देव्ये नमः। ऐश्वर्यलक्ष्मी नमस्तुभ्यं सर्वमङ्गलकारिणी। रूपं देहि रसं देहि सौभाग्यारोग्यसम्पदः। ॐ ह्रीं श्रीं ह्रीं ऐश्वर्यलक्ष्मी देव्ये नमः। ऐश्वर्यलक्ष्मी नमस्तुभ्यं सर्वमङ्गलकारिणी। रूपं देहि रसं देहि सौभाग्यारोग्यसम्पदः। ॐ ह्रीं श्रीं ह्रीं ऐश्वर्यलक्ष्मी देव्ये नमः। ऐश्वर्यलक्ष्मी नमस्तुभ्यं सर्वमङ्गलकारिणी। रूपं देहि रसं देहि सौभाग्यारोग्यसम्पदः। ॐ ह्रीं श्रीं ह्रीं ऐश्वर्यलक्ष्मी देव्ये नमः। ऐश्वर्यलक्ष्मी नमस्तुभ्यं सर्वमङ्गलकारिणी। रूपं देहि रसं देहि सौभाग्यारोग्यसम्पदः। ॐ ह्रीं श्रीं ह्रीं ऐश्वर्यलक्ष्मी देव्ये नमः। ऐश्वर्यलक्ष्मी नमस्तुभ्यं सर्वमङ्गलकारिणी। रूपं देहि रसं देहि सौभाग्यारोग्यसम्पदः। ॐ
ह्रीं श्रीं ह्रीं ऐश्वर्यलक्ष्मी देव्ये नमः। ऐश्वर्यलक्ष्मी नमस्तुभ्यं सर्वमङ्गलकारिणी। रूपं देहि रसं देहि सौभाग्य आरोग्य संपदः।